हरे कृष्णा। श्रीमद् भगवद गीता अथ 18 अध्यायः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वम् इच्छामि वेदितुम् त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्री भगवान् उवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्म फलत्यागं प्राहुस्त्यागं विचक्षणः। त्याज्यं दोषवत् इत्येके कर्म प्राहुर्मनीषिणः यज्ञदान तपः कर्म न त्याज्यम् इति चापरे। निश्चयं शृणु मे तत्र त्यागे भरत सत्तमा त्यागो हि पुरुषव्याघ्र त्रिविध संप्रकीर्तितः। यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं च तपश्चैव पावनानि मनीषिणाम्। एतानि अपि कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानिति मे पार्थ निश्चितं मतम् उत्तमम्। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागस्तामसः परिकीर्तितः। दुःखम् इत्येव यत् कर्म कायक्लेश भयात् त्यजेत् सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यम् इत्येव यत् कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव स त्यागः सात्विको मतः। न द्वेषति अकुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशय। नहि देहभृता शक्यं त्यक्तुं कर्माणि अशेषतः यस्तु कर्म फलत्यागी स त्यागीति अभिधीयते। अनिष्टम् इष्टं मिश्रं च त्रिविधं कर्मणः फलम् भवति अत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथक् विधम् विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। शरीर वाक् मनोभिर्यत्कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यति अकृत बुद्धित्वान् न स पश्यति दुर्मतिः। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य निलिप्यते हत्वापि स इमान् लोकान् हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविध कर्म संग्रह। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्याने यथावश्शृणुतान्यपि। सर्वभूतेषु येनेकं भावम् अव्ययम् ईक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। पृथक्त्वेन तु यज्ज्ञानम्
नानाभावान् पृथक् विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। यत्तु कृसन्वत् एकस्मिन् कार्ये सक्तम् अहेतुकम् अतत्त्वार्थवत् अल्पम् च तत्तामसम् उदाहृतम्। नियतम् संगरहितम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते। यत्तु कामेप्सुना कर्म स अहंकारेण वा पुनः क्रियते बहुलायासम् तत्राजसम् उदाहृतम्। अनुबन्धम् क्षयम् हिंसाम् अन्वेक्ष्य च पौरुषम् मोहादारभ्यते कर्म यत्तत्तामसम् उच्यते। मुक्तसंगो अनहंवादी धृत्युत्साह समन्वितः सिद्धि असिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। रागी कर्म फल प्रेप्सुर लुब्धो हिंसात्मको अशुचि हर्ष शोकान्वितः कर्ता राजसः परिकीर्तितः। अव्यक्तः प्राकृतः स्तब्धः शठो नैष्कृतिको अलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धिर्भेदम् धृतेश्चैव गुणतस्त्रिविधम् शृणु प्रोच्यमानम् अशेषेण पृथक्त्वेन धनञ्जय। प्रवृत्तिम् च निवृत्तिम् च कार्याकार्ये भयाभये बन्धम् मोक्षम् च या वेत्ति बुद्धि सा पार्थ सात्विकी। यया धर्मम् अधर्मम् च कार्यम् च कार्यमेव च अयथावत् प्रजानाति बुद्धि सा पार्थ राजसी। अधर्मम् धर्मम् इति या मन्यते तामसावृता सर्व अर्थान् विपरीतांश्च बुद्धि सा पार्थ तामसी। धृत्या यया धारयते मनः प्राणेन्द्रिय क्रिया योगेन अव्यभिचारिण्या धृति सा पार्थ सात्विकी। यया तु धर्म कामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृति सा पार्थ राजसी। यया स्वप्नम् भयम् शोकम् विषादम् मदमेव च न विमुञ्चति दुर्मेधा धृति सा पार्थ तामसी। सुखम् तु इदानीम् त्रिविधम् शृणु मे भरतर्षभ अभ्यासात् रमते यत्र दुःखान्तम् च निगच्छति। यत्तत् अग्रे विषम् इव परिणामि अमृतोत्तपम् तत्सुखम् सात्विकम् प्रोक्तम् आत्मबुद्धि प्रसादजम्। विषय इन्द्रिय संयोगात् यत्तत् अग्रे अमृतोत्तपम् परिणामे विषम् इव तत्सुखम् राजसम् स्मृतम्। यदग्रे च अनुबन्धे च सुखम् मोहनमात्मनः निद्रालस्य प्रमादोत्थम् तत्तामसम् उदाहृतम्। न तदस्ति पृथिव्याम् वा देवी देवेषु वा पुनः सत्त्वम् प्रकृतिजैर्मुक्तम् यदेभिः स्यात् त्रिभिर्गुणैः। ब्राह्मण क्षत्रिय विषाम् शूद्राणाम् च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः। शमो दमस्तपः शौचम् क्षान्तिरार्जवमेव च ज्ञानम् विज्ञानमास्तिक्यम् ब्रह्म कर्म स्वभावजम्। क्षौर्यम् तेजो धृतिर्दाक्ष्यम् युद्धे च अप्यपलायनम् दानम् ईश्वर भावश्च क्षात्रम् कर्म स्वभावजम्। कृषि गौरक्ष्य वाणिज्यम्
वैश्य कर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मणि अभिरतः संसिद्धिं लभते नरः स्वकर्म निरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तम अभ्यर्च सिद्धिं विन्दति मानव। श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेन अग्निरिवावृतः असक्त बुद्धि सर्वत्र जितात्मा विगत स्पृह नैष्कर्म्य सिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा शुद्धया विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयांस् त्यक्त्वा रागद्वेषौ व्यदुस्य च विविक्त सेवी लघ्वाशी यत्वा कायमानसः ध्यान योग परो नित्यं वैराग्यं समुपाश्रितः अहंकार बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावान् यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम् सर्वकर्माणि अपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादात् तवाप्नोति शाश्वतं पदम् अव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगम् उपाश्रित्य मच्चित्तः सत्तं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यति अथ चेत्त्वम् अहङ्कारात् न शोष्यसि विनङ्क्ष्यसि यद् अहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणा कर्तुं न इच्छसि यन्मोहात् करिष्यसि अवशोऽपि तत् ईश्वरः सर्वभूतानां हृदयेशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विमृश्य एतत् अशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूय शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते तम् मन्मना भव मद्भक्तो मद्याजी माम नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न अतपस्काय न अभक्ताय कदाचन न च अशुश्रूषवे वाच्यं न च मां यो अभ्यसूयति य इमं परमं गुह्यं
मद्भक्तेषु अभिधास्यति भक्तिं मयि परां कृत्वा मामेवैष्यति असंशयः न च तस्मात् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अध्येक्ष्यते च यैमम् धर्म्यं संवादमावयो ज्ञानयज्ञेन तेनाहमिष्टः स्यामिति मे मति श्रद्धावान् अनसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चित् एतत् श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चित् अज्ञान सम्मोहे प्रनष्टस्य धनञ्जय। अर्जुन उवाच नष्टो मोह स्मृतिर्लब्धा त्वत्प्रसादात् मयाच्युत स्थितोऽस्मि गतसन्देह करिष्ये वचनं तव। संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादम् इमम् अश्रोषम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुतवान् तदेतत् गुह्यम् अहम् परम् योगम् योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं। राजन् संस्मृत्य संवादम् इमम् अद्भुतम् केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः। तच्च संस्मृत्य रूपम् अति अद्भुतम् हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत् श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यास योगो नाम अष्टोदशोऽध्यायः। यदक्षरपदभ्रष्टम् मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। हरये नमः।